परमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वं पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्यं युक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मतः। ये त्वक्षरमनिर्देक्ष्यम् मव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थमचलं ध्रुवम् सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहावद्भिरवाप्यते। ते तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येनैव योगेन मां ध्यन्त उपासते। तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां मय्येव मनः मयि बुद्धिं निवेशय निवासिष्यासि मय्येव अतः ऊर्ध्वं न संशयः। अतः चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि पूर्वं सिद्धिं न वाप्स्यसि। अथैतादप्यसक्तोऽसि कर्तुं न योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मदान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानं विशिष्यते। ध्यानात् कर्मफलत्यागं त्यागाच्छन्ति अनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समः दुःखसुखक्षमी सन्तुष्टो सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितो मनो बुद्धिर्यो मद्भक्तः स मे प्रियः। यस्मान्नो द्विजतेर्लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तोर्यः स मे प्रियः। अनापेक्ष शुचिर्दक्षा
उदासीनो गतव्यथा सर्वारम्भ परित्यागी यो मद्भक्त स मे प्रियः यो न हृष्टि न द्वेष्टि न शोचति न काङ्क्षति शुभ परित्यागी भक्तिमन्य स मे प्रियः समः शत्रा च मित्रे च तथा मानापमानयो शीतोष्ण सुखदुःखेषु समः संगा विवर्जिता तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमत्तिर्यो भक्तिमान् मे प्रियो नरः ये तु धर्मामृतमिदं यतोत्कं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रिया ॐ तस्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे नाम द्वादशोऽध्यायः इति द्वादशोऽध्यायः समाप्तः।